तृणुष्वमुनिशार्दूलसूर्यस्य कवचं शुभम् शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम् देदीप्यमानमुकुटं देप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत् मे भास्करः पातु ललाटं मेमितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वा मे मानदः पातु कण्ठं मे सुरवन्दितः कन्धौ प्रभाकरः पातु वक्षः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वसगाः सर्वसिद्धयः सुस्नातो यो जपेत् स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति तो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं च क्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैच्छस्समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवित्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुगुह्यं सनातनम् येन सर्वा नरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं वहं जपे नित्यं पक्षहि परमं शिवं सर्वमङ्गला माङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्वमिवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको हेष तेजस्वीरश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्तिः एष ब्रह्मश्च विष्णश्च महेन्द्रो धनदः कालो यमः पितरो वसवः साध्या यस्विनो मरुतो मनुः ని ప్రజా ఋతు కదిత్య సవిత సూర్య ఖగాగవస్తిమాన్ సువర్ణ సదృశుభానురణ్యరేతర హరిదస్వ సహస్రాి సప్తసప్తిరీచిమాన్విరోదన శంభు मतांडकुंसुम्यगर्भि तपनो भास्कर रवि अग्निगर्भो दिधे पुत्र शिन्नाशन नाथस्तमो भेदि ऋग्यजुस्सामपारगः घना वृष्टिरपामित्रः विन्ध्यवीधि प्लवङ्गमः आतपी मण्डली मृत्यु पिङ्गळः सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मान्नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमाय नमः ज्योतिर्गणानां पतये दिनाधिपतये नमो नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसु आदित्याय नमो नमः नम उग्राय वीराय सारङ्गाय नमो नमः नम पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवक्षसे भास्वते सर्वभक्षाय रौद्राय नमः तमुज्ञाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नज्ञाय देवाय ज्योतिषां नमः तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रवये लोकसाक्षिणे नाशयत्येष वैभूतं तदेव सृजति प्रभुः आयत्येष तपत्येष वर्षत्येषा गवस्तिभिः येष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एव अग्निहोत्रं च फलं चैव अग्निहोत्रिणां वेदाचक्रतवच्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः येन मापक्सु पृच्छ्रेषु कान्तारेषु भयेषु च कीर्तियन्तुरुषः कश्चित् नावसीदति राघवा पूजयस्वैनमेकाग्रः देवदेवं जगद्पतिं ये तत् त्रिगुणितं जप्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगामचायथागतम् एतत् श्रुत्वा महातेजः नष्टशोको भवत्तथा धारयामासुप्रीतः राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य ज्यप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्या शुचिर्भूत्वा अनुरादाय वीर्यवान् रावणं प्रेक्ष हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य धृतो भवत् अध रविरवदन्निरीक्ष्य रामं मुदितामनाः परमं प्रहृष्यमाणः निसिचरपति संक्षयं विदित्वा सुरगण मध्यगतो वचस्त्वरेति